सर्वेभ्यः नमस्कारः अहं द्वादशस्तोत्रं गायामि वन्दिता शेषवन्द्योरुदन्दारकं चन्दनाचर्चितोदारपीनांसकम् इन्दिरा चञ्चलाङ्गनीजाचितं मन्दरोद्धारिवृत्तोद्भुजाभोगिनं प्रीणयामो वासुदेवम् देवतामण्डलाखण्डमण्डलम् प्रीणयामो वासुदेवम् सृष्टिसंहारलीलाविलासाततं पुष्टशाद्गुण्य सद्विग्रहोल्लासिनम् दुष्टनिःशेषसंहारकर्मोद्यतं हृष्टपुष्टातिशिष्टप्रजासंश्रयम् प्रीणयामो वासुदेवम् उन्नतप्रार्थिताशेषसंसाधकं सन्नतालौकिकानन्ददं श्रीपदं भिन्नकर्माश्रयप्राणिसम्प्रेरकं तन्न किं नीतिविद्वत्सु मीमांसितं प्रीणयामो वासुदेवम् विप्रमुख्यै सदा वेदवादोन्मुखे सुप्रतापैक्षितीशेश्वरैश्चार्चितम् अप्रतर्त्योरुसं विद्गुणं निर्मलं सप्रकाशाजरानन्दरूपं परं प्रीणयामो वासुदेवम् अत्ययो यस्य केनापि न क्वापि प्रत्ययो यद्गुणेषूतमानं परः सत्यसङ्कल्प एको वरेण्यो वशी मत्यनूनैः सदा वेदवादोदितः प्रीणयामो वासुदेवम् पश्यतां दुःखसन्ताननिर्मूलनं दृश्यतां दृश्यतामित्यदेशार्चितं नश्यतां दूर्यदं सर्वदाप्यात्मकं पश्यतां स्वेच्छया सज्जनेष्वागतं प्रीणयामो वासुदेवम् अग्रजं यस्य सद्यजमग्र्याकृतिं विग्रहो यस्य सर्वे गुणायैव हि उग्र आद्योऽपि यस्यात्मजाभ्यात्मज सद्गृहीतः सदा यः परं दैवतं प्रीणयामो वासुदेवम् अच्युतो यो गुणैर्नित्यमेवाखिलैः प्रच्युतो शेषदोषैः सदा पूर्तितः उच्यते सर्ववेदोरुवादैरजः प्रच्युते ब्रह्मरुद्रेन्द्रपूर्वैः सदा प्रीणयामो वासुदेवम् धार्यते येन विश्वं सदा जादिकं वार्यते शेषदुःखं निजध्यायिना पार्यते सर्वमन्येन यत्पार्यते कार्यते चाखिलं सर्वभूतैः सदा प्रीणयामो वासुदेवम् सर्वपापानि यः संस्मृते संक्षयं सर्वदा याति भक्त्या विशुद्धात्मना सर्वगुर्वादिगीर्वाणसंस्थानजः कुर्वते कर्म यद्वीतये सज्जना प्रीणयामो वासुदेवम् अक्षयं कर्म यस्मिन् परे स्वर्पितं प्रक्षयं यान्ति दुःखानि यन्नामदः अक्षरो योजरः सर्वदैवामृतः कुक्षिदं यस्य विश्वं सदा जादिकं प्रीणयामो वासुदेवम्
धन्यवादः।